श्री शिरडि साई अष्टोत्तरशतनामावलिः। ॐ ऐं ह्रीं श्रीं क्लीं साईनाथाय नमः। ॐ लक्ष्मीनारायणाय नमः। ॐ श्री रामकृष्ण शिवमारुत्यादिरूपाय नमः। ॐ श्री शेषसायिने नमः। ॐ गोदावरीतटशिरिडीवासिने नमः। ॐ भक्तहृदयालयाय नमः। ॐ सर्वहृद्वासिने नमः। ॐ भूतावासाय नमः। ॐ भूतभविष्यद्भाववर्जिताय नमः। ॐ कालातीताय नमः। ॐ कालाय नमः। ॐ कालकालाय नमः। ॐ कालदर्पदमनाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ अमर्त्याय नमः। ॐ मर्त्याभयप्रदाय नमः। ॐ जीवाधाराय नमः। ॐ सर्वाधाराय नमः। ॐ भक्तावनसमर्थाय नमः। ॐ भक्तावनप्रतिज्ञाय नमः। ॐ अन्नवस्त्रदाय नमः। ॐ आरोग्यक्षेमदाय नमः। ॐ धनमाङ्गल्यदाय नमः। ॐ बुद्धिसिद्धिदाय नमः। ॐ पुत्रमित्रकळत्रबन्धुदाय नमः। ॐ योगक्षेमवहाय नमः। ॐ आपद्बान्धवाय नमः। ॐ मार्गबन्धवे नमः। ॐ भुक्तिमुक्तिस्वर्गापवर्गदाय नमः। ॐ प्रियाय नमः। ॐ प्रीतिवर्धनाय नमः। ॐ अन्तर्यामिने नमः। ॐ सच्चिदात्मने नमः। ॐ आनन्दाय नमः। ॐ आनन्ददाय नमः। ॐ परमेश्वराय नमः। ॐ परब्रह्मणे नमः। ॐ परमात्मने नमः। ॐ ज्ञानस्वरूपिणे नमः। ॐ जगतः पित्रे नमः। ॐ भक्तानां मातृदातृपितामहाय नमः। ॐ भक्ताभयप्रदाय नमः। ॐ भक्तवत्सलाय नमः। ॐ भक्तानुग्रहकाराय नमः। ॐ शरणागतवत्सलाय नमः। ॐ भक्तिशक्तिप्रदाय नमः। ॐ ज्ञानवैराग्यदाय नमः। ॐ प्रेमप्रदाय नमः। ॐ संशयहृदयदौर्बल्यपापकर्मवासनाक्षयकराय नमः। ॐ हृदयग्रन्थिभेदकाय नमः। ॐ कर्मध्वंसिने नमः। ॐ शुद्धसत्त्वस्थिताय नमः। ॐ गुणातीतगुणात्मने नमः। ॐ अनन्तकल्याणगुणाय नमः। ॐ अमितपराक्रमाय नमः। ॐ जयिने नमः। ॐ दुर्धराक्षोभ्याय नमः। ॐ अपराजिताय नमः। ॐ त्रिलोकेष्वविघातगतये नमः। ॐ अशक्यरहिताय नमः। ॐ सर्वशक्तिमूर्तये नमः। ॐ सुरूपसुन्दराय नमः। ॐ सुलोचनाय नमः। ॐ बहुरूपविश्वमूर्तये नमः। ॐ अरूपाव्यक्ताय नमः। ॐ अचिन्त्याय नमः। ॐ सूक्ष्माय नमः। ॐ सर्वान्तर्यामिने नमः। ॐ मनोवागतीताय नमः। ॐ प्रेममूर्तये नमः। ॐ सुलभदुर्लभाय नमः। ॐ असहायसहायाय नमः। ॐ अनाथनाथदीनबन्धवे नमः। ॐ सर्वभारभृते नमः। ॐ अकर्मानेककर्मसुकर्मिणे नमः। ॐ पुण्यश्रवणकीर्तनाय नमः। ॐ तीर्थाय नमः। ॐ वासुदेवाय नमः। ॐ सतां गतये नमः। ॐ सत्परायणाय नमः। ॐ लोकनाथाय नमः। ॐ पावनानघाय नमः। ॐ अमृतांशवे नमः। ॐ भास्करप्रभाय नमः। ॐ ब्रह्मचर्यतपश्चर्यादिसुकृताय नमः। ॐ सत्यधर्मपरायणाय नमः। ॐ सिद्धेश्वराय नमः। ॐ सिद्धसङ्कल्पाय नमः। ॐ योगेश्वराय नमः। ॐ भगवते नमः। ॐ भक्तवस्याय नमः। ॐ सत्पुरुषाय नमः। ॐ पुरुषोत्तमाय नमः। ॐ सत्यतत्त्वबोधकाय नमः। ॐ कामादिषड्वैरिध्वंसिने नमः। ॐ अभेदानन्दानुभवदाय नमः। ॐ सर्वमतसम्मताय नमः। ॐ श्रीदक्षिणामूर्तये नमः। ॐ श्रीवेङ्कटेशरमणाय नमः। ॐ अद्भुतानन्तचर्याय नमः। ॐ प्रपन्नार्तिहराय नमः। ॐ संसारसर्वदुःखक्षयकराय नमः। ॐ सर्ववित्सर्वतोमुखाय नमः। ॐ सर्वान्तर्बहिस्थिताय नमः। ॐ सर्वमङ्गलकराय नमः। ॐ सर्वाभीष्टप्रदाय नमः। ॐ समरससन्मार्गस्थापनाय नमः। ॐ श्री सच्चिदानन्दसमर्थसद्गुरु श्री सायिनाथाय नमः। इत्यष्टोत्तरशतनामावलिः।